पन्था सत्पतिर्मामहे मे गावाचे तिष्ठो असुरो मघोनाः। श्रीविष्णोऽग्ने दशभिः सहस्रैर्वैश्वानरत्यरुणश्चिकेत यो मे सदा च विंशतिं च गोनां हरी च युक्ता सुदुरा दधाति। वैश्वानरसुष्टुतो वावृधानोऽग्ने गच्छत्यरुणाय शर्म। देवा ते अग्ने सुमतिं च कानो न विष्ठाय नवमन्त्रसदस्युः। यो मे गिरस्तु विजातस्य पूर्वीर्युक्तेनाभित्यरुणो गृह्णाति। यो मयिति प्रवोचत्यश्वमेधाय सूरये ददृजासनिं यते सनं मेधामृतायते। यस्य मा परुषा सदमुद्धर्षयन् चुक्षणाः अश्वमेधस्य दानाः सोमाजिपत्याशिरः। इन्द्राग्नी सददाम्यश्वमेधे सुवीर्यम् क्षत्रं धारयतं बृहद्दिवि सूर्यमिवाजनम्। समिद्धो अग्निर्दिवि रोचिरश्रेत्प्रत्यङ्गुषसमुर्विया विभाति। ये दिप्राची विश्ववारानमोभिर्देवा ईलानाहविषा घृताची। समिध्यमानो अमृतस्य राजसि हविष्कृण्वन्तं सरसे स्वस्तये। विश्वं सधत्ते द्रवीणं यमिन्वस्यादित्यमग्ने नि च धत्त यत्पुनः। अग्ने श्रद्धमहते सौभगाय तव द्युम्नान्युत्तमानि सन्तु। सन्ध्यास्पत्यं श्रियममागृणुष्वशत्रुयतामभितिष्ठामहांसि। समिद्धस्य प्रमहसोऽग्ने वन्दे तव श्रियम्। ऋषभोद्युम्नवाङ्गसि समध्वरेष्विध्यसे। समिद्धो अग्नाहुरदेवान्यक्षिस्वध्वर त्वं हि हव्यमानसि। आजुहोतादुपश्यताग्निं प्रयत्यध्वरे वृणीध्वं हव्यवाहनम्। पर्यमामनुषो देवता दिव्या धारयन्त। अर्चन्ति त्वा मरुतः पूतदक्षास्त्वमेषामृषीरिन्द्रासि धीराः। अनुयदीं मरुतो मन्दसानमार्चन्निन्द्रं पभिवांसं सुतस्य। आदत्तवज्रमभियदहिंहन्नपो जह्वीरसृजत्सर्पबाहु। उत ब्रह्माणो मरुतो मे अस्येन्द्रसोमस्य सुहृदस्य पेयाः। तदधिहव्यं मनुषेका अविन्ददहन्नहिं पपिबान्द्रोऽस्य। आद्रोदसी वितरं विष्कभाग्यसंविव्यानश्चिद्धियसे मृगङ्काः। जिगर्तिमिन्द्रो अपजर्गूराणः प्रतिश्वसन्तमवदानवं हन्। अध क्रत्वा मघवन्तुभ्यं देवा अनुविश्वे अददुः सोमपेयम्। यः सूर्यस्य हरितः पतन्ति पुरः सतीरुपराजेत शेखः। नवयदस्य नवतिं च भोगान् साकं वज्रेण मघवा विवृश्चत्। अर्चन्तीन्द्रं मरुतः सधस्थे त्रैष्टुभेन वचसा बाधदद्या। सखा सख्ये अपधत्तूयमग्निरस्य क्रत्वा महिषात्रिशतानि। दीयाकमिन्द्रो मनुषः सुतं पिबद्वृत्रहत्याय सोमम्। श्रीयच्छतामहिषाणामघोमास्त्रीसरांसि मघवा सोम्यापाः। विश्वे अह्वन्त देवाभरमिन्द्राय यदहिं जघान। जनायत्सहस्यैरयातं गृहमिन्द्रयूजुवानेभिरस्मैः। अन्वानो अत्र सरथं ययाथ कुत्सेन देवैरवनोर्हसुष्णम्। प्राण्यच्चक्रमाबृहः सूर्यस्य कुत्सायान्यद्वरीवो जातवेकः। अनासो दस्योऽमृणोपधेन निर्दुर्यो नावृणं वृद्धवाचः। स्तोमासस्त्वारोदीपीतेरवर्धन्नरन्धयो वैतसिनाजपिप्रुम्। आत्वा वृजिष्वा सख्याय चक्रे वचन् भक्तिरपि वत्सोमस्य। नवग्वासः सुतसोमास इन्द्रं दशग्वासो अभ्यर्चं चर्कैः। द्रव्यं त्रिदूर्वमभिधानवन्तं तं चिन्नरः ससमाना अपव्रन्। ततो देवरीचराणि विद्वान् वीर्यामघवञ्जा चकर्थ। तासो नव्या गृणवस्तविष्ठप्रेदुता ते विदधेषु ब्रवाम। एता विश्वाजकृवान्द्रभूर्यपरीतो जरुषा वीर्येण। याचिन्वज्रं गृणवोदृष्ट्वान्नते भक्ताविष्या अस्ति तस्याः। इन्द्रब्रह्म क्रियमाणाजुषस्वजाते सविष्टनव्या अकर्म। वस्त्रेव भद्रा सुकृता वसूयूरधन्नधीरस्वपा अदक्षम्। वा अस्य वीरं को अपश्यदिन्द्रं सुकरधमीयमानं हरिभ्याम्। यो राजा वज्री सुतोममिच्छन् ततो गोगन्ता पुरुहूतभूति। आचक्षं परमस्य सस्वरुग्रं निधातुमन्वाजमिच्छन्। अवृच्छमन्याम् उददेव आहुरिन्द्रं नरो बुबुधानादेव। वयं सुते याते कृताईन्द्रब्रवामयानि नो युयोषः। वेदविद्वान् शृणवच्च विद्वान् महतेजं मघवा सर्वसेनः। स्थिरं मनश्च कृणे जातयिन्द्रवेषीदेको युधये भूयसश्चित्। अस्मानं चिच्छवसादिद्युतो वीतो गवामूर्वमुश्रियाणाम्। परो यत्त्वं परमाजनिष्ठाः परावतिश्रुत्यं नाम बिभ्रत्। अतश्चिदिन्द्रादभयन्त देवा विश्वा अपो अजयद्दासपत्नीः। तुभ्येदेते मरुतस्तु सेवा अर्चन्त्यर्कं शृण्वन्त्यन्धाः। अहिमोहानमपासयानं प्रमाजाभिर्माजिनं सक्षदिन्द्राः। विषोमृधो जनुषादानमिन्वन्नहङ्गवामघवन् सञ्जगानः। अत्रादासस्य नमूचे शिरो यदवर्तयो मनवे गातुमिच्छन्। युजं हि मामकृथा आदिन्द्रशिरो दासस्य नमूचेर्मथायन्। अस्मानं चित्स्वर्या अम्बर्तमानं प्रचक्रे वरोदसी मरुद्भ्यः। स्त्रियो हि दासायुधानि चक्रे किम्माकरन्नबला अस्य सेनाः। अन्तर्ह्यख्यदुभे अस्य धेने अथोपप्रैद्युधयेतस्विमिन्द्राः। समत्रगावोभितो नवन्ते हेह वत्सैर्वियूतायदासन्। सन्ता इन्द्रो असृजदस्य सागैर्यदीं सोमासुषुतामन्तन्। यदीं सोमाबभृधूतामन्तन्नरो रवीदृढभस्सादरेषु। पुरन्दरः कविवान् इन्द्रो अस्य पुनर्गवामददादुश्रियाणाम्। भद्रमिदं ऋषवाग्ने अक्रङ्गवां चत्वारि ददतः सहस्रा। ऋणञ्जयस्य प्रजातामघानि प्रत्यग्रहेष्मनृतमस्य नृणाम्। सुभेदसम्मावसृजन्त्यस्तङ्गवां सहस्रैरुषमासो अग्ने। देवा इन्द्रममन्तः सुदासोक्तोर्योष्टौ परितज्ञायाः। औच्छत्सरात्रि परितज्ञायां निरञ्जये राजनिरुषमाणाम्। आद्यो न वाजी रघुरज्यमानो बभ्रश्चत्वार्यसहस्रा। चतुःसहस्रं गव्यस्य पश्वः प्रत्यग्नभीष्मरुसमेष्वग्ने। घर्मश्चित्तप्तः प्रवृजेय आसीदयस्मयस्तं वादामविप्राः। इन्द्रो रथाय प्रपदं कृणोति यमध्यस्तान्मघवा वाजयन्तम्। यूथेव पश्वोऽभ्यो नोति गोपारिष्टो याति प्रथमस्विषासन्। आप्रद्रवहरिभो मा विवेनः पिशङ्गराते अभिनः सचस्व। महित्वदिन्द्रवस्यो अन्यतस्य मेनांश्चिज्जनीवतश्चकर्थ। सहसहाजनिष्टरे इन्द्र इन्द्रियाणि विश्वा। राजोदयस्सुदुघा भव्रे अन्तर्विज्योतिषा संववृत्तत्तमो वः। अनवस्ते रथमस्वाय दक्षं कर्तावज्रं पुरोदद्युमन्तम्। ब्रह्माण इन्द्रं महयन्तो अर्कैरवर्धयन्नः देहं तवावु। कृष्णे यत्ते वृषणो अर्कमर्थानिन्द्रग्रावाणो अदितिः सजोषाः। अनस्वासो ये पवयो रथा इन्द्रेषिता अभ्यवर्तन्त दस्यून्। प्रते पूर्वाणि करणानि वोचं प्रणोतनामघवन्या चकर्थ। शक्ति वो यद्विभरा रोदसी उभे जयन्नपो मनवेदानुचित्राः। तदिन्नुते करणं दस्मविप्राहिण्यघ्नन्नोजो अत्राविवीताः। कृष्णस्य चित्परी माया गृह्णाः प्रपित्वं यन्नपदस्योऽङ्ग्रसेधः। त्वमवो यदवे दुर्वसायारामयः सुदुघाः पारयिन्द्र। उग्रमायातमवाहो हकुत्सं संभयद्वाभूषणारं देवाः। इन्द्राकुत्सामहामानारथेना वामत्या अपि कर्णे वहन्तु। निःश्रीमध्योधमथो निःषधस्तान्मघो नो हृदो भारतस्तमांसि। पादस्य युक्तान् सुयुजस्थितस्वान् कविस्तीरेषो अयगन्नरस्युः। विश्वे ते अत्र मरुतः सखा जगेन्द्रब्रह्माणि तवीषीमवर्धन्। सूरश्चिद्रथं परितज्ञायां पूर्वं नरदुपरं जुजुवांसम्। भरच्चक्रमेतसंव्रीणाति पुरो दधत्सनिष्यति क्रतुं नः। आयञ्जना अभिचक्षे जगामेन्द्रः सखायं सुतसोममिच्छन्। मदङ्ग्रावाववेदिं भ्रियातेजस्य हीरमध्वर्यवस्तरन्ति। ये चाकनन्त चाकनन्तनूते मत्ता अमृतमोते अम्भारन्। राबन्धियज्ञो धेह्यो योजनेषु येषु ते स्याम। अदर्दरुत्समसृजविकानि त्वमन्नवान् बद्धधानाः। महान्तमिन्द्रपर्वतं वियद्वस्त्रियो विधारा अपदानवं घन्। त्वमुत्साङ्कृतभिर्बद्धधानां भूधः पर्वतस्य वज्रिन्। अहिंसिरुग्रप्रयूतं दयानं जघन्वाङ्गिन्द्रतवीषीमधत्ताः। यस्य जन्महतो निर्मृगस्य वधर्जगानतवीषीभिरिन्द्राः। ययेकयितप्रजन्मन्यमान आदस्मादन्यो अजनिष्टतव्यान्। यन्तीरेषां स्वधया मदन्तं विहोनपातं सुबृधं तमोगाम्। प्रधर्मादानवस्य भामं वज्रेण वज्रीनिजघानसुष्णम्। यन्तीरस्य क्रतोभिर्निषत्तममन्मनो विदरितस्य मन्म। यदीन्द्रप्रभृतामतस्य युयुत्सन्तं तमसि हर्ण्येधाः। यन्तीरित्थाकत्वयं सयानमसूर्ये तमसि वावृधानम्। तं जिन्मन्दानो वृषभः सुतस्योच्चैरिन्द्रो अपगूर्या जघान। उद्यन्द्रो महते दानवायवधर्यमिष्टसहो अप्रतीतम्। यदीं वज्रस्य प्रभृतौ दया भविश्वस्य जन्तोरधमञ्चकार। यन्निजर्णं मधुपं सयानमसिन्वं वव्रं मह्यादुग्रः। अपादमत्रं महतावधेन निदुर्यो नावृणं वृद्धवाचम्। को अस्य दुष्पन्तवीषीं वरादये को धना भरते अप्रतीतः। इमे चेदस्य जयसो न देवीन्द्रस्यौजसो भियसा जिहाते। न्यास्मै देवी स्वधितिर्जिहीत इन्द्राय गातुरुषतीव देवे। संयतो युवते विश्वमाभिरनुस्वधामे क्षितयो नमन्त। एवन्नत्वा सत्त्वं पाञ्चजन्यं जातं शृणोमि यशसञ्जनेषु। तं मे जगर्भ आससो न विष्टं दोषावस्तोर्भवमानास इन्द्रम्। एवा हि त्वामृतुधा यातयन्तं मघामित्रेभ्यो ददतं शृणोमि। किन्ते ब्रह्माणो गृहते सखायो ये त्वायानि ददुः काममिन्द्र। भद्रं नो अपि वातयमनाः। हरिः ओम्। मही महे तपसे दीध्येन्द्रायेत्था तपसे अतौ जाने। यो अस्मै सुमतिं वाजसादौ स्तुतो जने समर्यस्विकेन। सत्त्वन्न इन्द्रभियसानो अर्कैर्हरीणां या वक्षो अभिप्रायः सक्षिजनान्। न ते इन्द्राभ्या अस्मदृष्ट्वायुक्तासो अब्रह्मदायसन्। तिष्ठारथमधिकं वज्रहस्तारस्मिन् देवयमसे स्वस्वाह। गुरुयत्तयन्द्रसंयुक्तागमे जगर्थोर्वरासुयुध्यन्। दक्षे सूर्याय चिलोकशिस्ते वृषा समत्सु दासस्य नाम चिते। भयं ते त इन्द्रये च नरः शब्दो जज्ञानायाश्चरसाः। आस्माञ्जगम्यादहिपदत्वा भगो न हव्यः प्रभृतेषु चारुः। वृक्षेण्यमिन्द्रत्वे योजो नृणानि च ऋतमानो अमर्तः। तनयेनीं वसवानो रयिन्दाः कार्यस्तुषेतु विमघस्य दानम्। एवान इन्द्रोतिभिरवपाभिगृह्णतः सूरकारून्। उदत्मजं ददतो वाजसादौ विप्रीमध्वसुषुतस्य चारोः। उदत्ते मा पौरुकुत्सस्य सूरेस्त्रसरस्योभिरणिनोरराणाः। परन्तु मादसस्येदासो अस्य गैरीक्षितस्य क्रतुभिर्नुसस्ते। उदत्ते मा मारुताश्वस्य सोनाः कृत्वा मघादो विदधस्य रातौ। सहस्रामेत्यवदानो ददानालोकवर्योपपूषेणार्चते। उदत्ते माध्वन्यस्य जुष्टा लक्ष्मण्यस्य सुहृदो यदानाः। बन्धारायः संवरणस्य ऋषेर्व्रजन्नगावः प्रजता अभिग्मन्। अजातशत्रुमजरास्वर्वत्यनुस्वधामीतादस्त्वमीयते। सुरोचनपचत ब्रह्मवाहसे पुरुष्कृताय प्रतरं दधातन। आयः सोमेन जठरमपि प्रदामन्दतमघवामघो अन्धसः। यदि मृगाय हन्तवे महावधः सहस्रभृत्यमुसनावधं यमत्। यो अस्मै धनमुदराय सोमं सुनोति भवति द्युमाङ्गः। अपापचक्रस्तनुष्टिमोहति तनो शुभ्रमघवायष्टवासकः। यस्यावधीपितरं यस्य मातरं यस्य शक्रो भ्रातरं नादयीषते। देवीद्वस्य प्रयताय शङ्करो न किल्बीषादीषते वस्व आकरः। न पञ्चभिर्दशभिर्वज्ञारभं नासुन्ददासयते पुष्यदाचन। जिनादिवेदमुजाहन्ति वाधुनिरारे भयुं भजति गोमतिव्रजे। वित्तक्षणः समृदौ चक्रमासजोन्मदो वृधः। इन्द्रो विश्वस्य सविता विभीषणो यथा वशं नयति दासमार्याः। समीं फलेरजति भोजनं मुषे विदासुषे भजति सूनरं वसु। दुर्गे जनध्रीयते विश्वा पुरुषनो यो अस्य तवीषीमचुक्रुधत्। संयज्जनौ सुधनौ विश्वसर्धसामभेदिन्द्रो मघभागोषु शुभ्रिषु। अन्यमकृतप्रवेपण्युधीं गव्यं सृजते सत्त्वभिर्धुनीः। सहस्रसामाग्निवेशिं गृणीषे सत्त्वीमग्न उपमां केतुमर्यः। तस्मापः संयतः पीपयन्त तस्मिन् क्षत्रममामद्वेषमस्तु। यस्ते साधिष्टो वस इन्द्रक्रतुष्टमाभर। अस्मभ्यं दर्शनीसहं तस्मिन् वाजेषु दुष्टरम्। यदिन्द्रते ततस्रो यच्छूरसन्ति तिस्रः। यद्वा पञ्चक्षितीनामवस्तत्सु नाभर। आते वो वरेण्यं मृषन्तमस्य होमहे। वृषाजोनिर्हिजग्निर आहूभिरिन्द्रदुर्मणिः। वृषाख्यशिराधसे जग्निरे वृष्णिरे सवाः। स्वक्षत्रं ते दृढन्मनः सत्राहमिन्द्रपौंस्यम्। त्वन्तमिन्द्रवत्यममित्रयन्तमद्रिवः। सर्वरथा चक्रतो नियाहि सवसस्पते। त्वामिद्वृत्रहन्तभजनासो वृत्तबर्हिषः। उग्रं पूर्वेषु पूर्व्यं भवन्ते वाजसादये। अस्माकमिन्द्रजुष्टरं पुरोयावानमादिषु। सयावानन्धने धने वाजयन्तमबाधुरम्। अस्माकमिन्द्रेहि नो रथमपापुरं ध्यात्। अयं सविष्टवार्यं दिविश्रवो दधीमहि दिविस्तोमं मनामहे। सागमदिन्द्रो यो वसूनां चिकेतद्दातुं दामनोरजीनाम्। धन्वतरो नवं सहस्रणानष्टकमानः पिबतु दुग्धमंसम्। आते हनो हरिवः पृष्ठे अनुत्वाराजन्नर्वतो न हिन्वं घेर्धर्मादेव पुरुहूत विश्वे चक्रण्णवृत्तं पुरुहूतरे पते मनोभिया मे अमते ऋतद्रिवः तथा दधिद्वाजरितादामृतकुविन्दस्तोरन्मघमन्पुरोवसुः एषग्रामेव जरिता इन्द्रेयत्तिवाचं बृहदाशुषाणः प्रसव्येन मघमण्यं श्रीराजः प्रदक्षिणिद्धरिभो मा विवेनः वृषात्वा वृषणं वर्धतु वहसे हरिभ्याम् स नो वृषावृषरथस्सुजिप्रवृषद्वरो वृषावजृम्भेदाः यो रोहितौ वाजिनो वाजिनीवान्त्रिभिः सदैः सजमानावजिष्ट यो ने समस्मै क्षिपयो नमन्तां सुरराजाय मरुतो दुभोजा सम्भारणाय दते सूर्यस्यायुष्मानो घृतपृष्ठः स्वन्ताः तस्मामृद्रावृषसोऽव्योच्छान्य इन्द्राय सुनभामेत्याह समिद्धाग्निर्वणवस्येर्नबर्हिर्युक्तग्रावासुतसोमो जराते रावानो यस्येषिरं वदन्ति यदध्वर्युर्हविषावसिन्धुम् अधूरियं प्रतिमिच्छन्ते दिजयीमादेवैषिमिषिराम् आसस्याद्रधाजघोषात् पुरोधहस्रापरिवर्तयाते न स राजाव्यदते यस्मिन्निन्द्रस्तीव्रं सोमं पिबति गोसखायम् आसत्वनैरजदिहन्ति वृत्तां क्षेदिक्षितिः सुभगो नाम पुष्यन् क्षेमे अभियोगे भवात्युभे वृतौ संयति सञ्जयाति प्रियः सूर्ये प्रियो अग्नाभवाति इन्द्राय सुतसोमो ददासत् पुरोष्ट इन्द्रराधसोऽभिद्भिरादिश्रतक्रतो अथा नो विश्वजर्षणे द्युम्ना सुक्षत्रमं भय यदीन्द्रश्रवायमिषं समिष्टदधिषे अप्रथे दीर्घश्रुत्तमं हिरण्यवर्णदुष्टरम् सुष्मासो ये ते अद्दिवो मेघनाकेतसापाः उभा देवा भविष्टाये दिवस्तग्मश्च राजसः उतो नो अस्य कस्य चिद्दक्षस्य तव वृत्रहन् अस्मभ्यं ब्रह्ममाभरास्मभ्यं रमणस्य ते नूत आभिरभिष्टिभिस्तव सर्वञ्छतक्रतो इन्द्रस्यामसुगोपाः सूरस्यामसुगोपाः यदिन्द्रचित्रमेघनास्तित्वादातमद्रिवः राधस्तन्नो विदध्वसौभयाहस्याभर जन्मन्यदेवरेण्यमिन्द्रद्युक्षन्तराभर विद्यापदस्य देवयमगोपालस्य रामणे यत्ते। यस्ते दित्सु मनो अस्ति श्रुतं बृहत्। तेन दृढाचिदद्रिवाजं दर्शिसातये मंहिष्ठं वो मघोनां राजानं दर्शनीनाम् इन्द्रमुपप्रशस्तये पूर्वेभिर्जुषे गिराः अस्मायित्काव्यं वच उक्थमिन्द्राय शंस्यम्। तस्माब्रह्मवागसे गिरो वर्धन्त्यत्र योगिनः शुम्भन्त्यत्रयः आयाह्यद्रिविश्रुतं सोमं सोमपते पिब वृषण्येन्द्रवृषभिर्वृत्तहन्तम वृषाग्राभावृषामदो वृषा सोमो अयं सुतः वृषण्येन्द्रवृषभिर्वृत्तहन्तम वृषात्वा वृषणं भुवे वज्रं चित्राभिरूतिभिः वृषण्येन्द्रवृषभिर्वृत्तहन्तम वज्रीवृषवस्तुरागाच्छुष्मीयारावृत्तासोमपावा युक्ताहरिभ्यामुपायासधर्माध्यन्दिने सवने वत्सलिन्द्राः यत्त्वा सूर्यस्वर्भागस्तमसा विद्यतासुरः अक्षेत्रविद्यता मुग्धो भुवनान्यदीधयोः सर्वानो रथयदिन्द्रमाया अवो दिवो वर्तमाना अवाहन् मूलं सूर्यं तमसा व्रतेन तुरीयेन ब्रह्मणा विन्दत्रीः मामिमं तव सन्तमत्रैरस्यादृग्भोभियसायारीत् त्वं मित्रासि सत्यराधास्तौ मेहावतं वरुणश्च राजा ग्रामो ब्रह्मायुयुजानस्य पर्यङ्कीरिणा देवान्नमसोपशिक्षन् अग्निसूर्यस्य दिविचक्षुराधात् स्वर्भानोरपमायाधुक्षते यं वै सूर्यं स्वर्भानस्तमसा विद्यतासुरः अत्रयस्तमन्वविन्दन्नह्या अन्ये अशक्नुवन् पूर्वां मित्रावरुणामृतायन् दिवो वा महः पार्थिवस्य बाले ऋतस्य वासदसिद्धासीधान्नो यज्ञायते वा पशुषो न वाजान् येनो मित्रवरुणो अर्यमायुरिन्द्रभुक्षा मरुतो जुषन्त नमोभिर्वाये दधते सुवृत्तिं स्तोमं रुद्राय मीहुषे सजोषाः आवां ज्येष्ठास्विना हुवध्यैवादस्य पद्मं रक्षस्य पुष्टौ दिवो असुराय मन्मप्रान्धां दीपयज्ञवे भरध्वम् प्रदक्षिणो दिव्यः कण्वहोता दिवः सजोषावादो अग्निः पूषाभगः प्रभृते विश्वभोजा आयन्नजग्मुरास्वस्वमाः प्रवोरयं युक्ता स्वं भरध्वं राजेषेव सेदधीतधीः सुसेवयेवैरौषिकस्य होताये वयेवा मरुतस्तुराणाम् प्रवो वायुं रथयुजं कृणध्वं रदेवं विप्रं परिहारमर्कैः। ध्यवरदसामः पुरन्धेर्वस्वीर्नो अत्र पत्नीराधियेदुः उपवयेषे मन्देभिः सूरैः प्रयक्रीदिवस्तिरयद्भिरर्कैः उषासानक्ता विदुषीव विश्वमावहतो मर्त्याय यज्ञम् अभिवो अर्चे भोष्यावतो नृन्वास्तोष्मदिन्द्रस्तारन्द्राणः धन्यासजोषाधिषणा नमोभिर्वनस्पतीङ्रोषधीराजयेषे ऋतेन स्तने पर्वताः सन्तु स्वैतवो एव तवो न वीराः हरितात्यो यजतः सदा नो वर्धान्नः संसन्नर्यो अभिष्टौ कृष्णो अस्तोषि भूम्यस्य गर्भम् कृतो न पादमवां सुवृत्ति नीते अग्निरेतरेण सूरैः सोदृष्टे सोदरीनाधिपना कथामहे रुद्रियाय ब्रवामकद्रायेति विदुषे भगाय आवोषधीर्वन्धुद्यौर्वना गिरयो वृक्षकेशाः शृणोदूरभूर्जां पतिर्गिरस्वनवस्तरीयाङ्गिशिरः परिज्ञा शृण्वन्त्वापः पुरो न शुभ्राः परिस्रुतो विदाजिन्नुमान्तो ये वदेवाब्रवामदस्मावाजन्धानाः वयश्च न सुभ्वा आवायन्ति क्षुभामर्तमनूयतं वधस्मैः आयैर्याणि पार्थिवानि जन्मा पश्चाच्छासुमकायवोदनम् वर्धन्तां द्यावो गिरश्चन्द्राग्रा उदावर्धन्तामभिराधार्णाः परे परे मे जरिमानि धायि वरोत्रीवा शक्राया पाजुभिश्च शिषक्तु माता महीरदानस्मत्सूरिभिर्विभस्तजुवणीः अथादादेव नमसा सुतानो नेवया मरुतो अच्छोक्तौ प्रस्रवतो मरुतो अच्छोक्तौ मानोभिर्बुद्ध्या निषेधादस्माकं भूतुपमाधिगणीः इति चिह्नप्रदायै पशुपत्यै देवा सोमनते मर्त्यो वा देवा सोमनते मर्त्यो वा अत्रा शिवां तन्वो धासिमस्याधरां चिन्मे निर्जग्रसीत तां वो देवास्तुमतिमूर्तयन्ती विषमस्यामवदभस्वधारोः सा नः सुदानुर्मृणयन्ती देवी प्रतिद्रवन्ती श्रीराजगम्याः अभिनैलायूतस्य मातास्मन्नदीभिरुर्वशीवागृणातु उर्वशी वागृहद्दिवागृणानाभ्योन्वाराभृतस्यायोः शिशक्तुरमूर्जव्यस्य पुष्टेः नन्दमावरुणन्दीधीर्मित्रं भगवतीजं नो नमस्याः बृहज्जोनिः पञ्चहोताशृणोत्तपन्थासुरोमयोभुः। प्रतीमे स्तोममतिर्जगृभ्यात् सोऽनम् न माता हृद्यम् सुसेवम् ब्रह्म प्रियम् देवहीतं यदस्त्यहम् मित्रे वरुणे जन्मयोः वीरकवितामम् कवीनामुनत्तेन अभिमध्वा घृतेन नामसो निप्रयता हितानि चन्द्राणि देवः सविता सुवाति समिन्द्रनो मनसाने दिगोभिस्तं सूरभिर्हरिभस्तां स्वस्ति तं ब्रह्मणा देवहितं यदस्ति तं देवानां सुमत्या यज्ञियानाम् देवो भगस्य पिता राजो अंस इन्द्रो वृत्तस्य सञ्चितो धनानाम् भूतावाज उत वापुरम् धिरवन्तु नो अमृतासस्तुरासाः मरुत्वतो अप्रतीतस्य जिष्णोरजो यदः प्रब्रवामा घृतानि तदे पूर्वे मघवन्नापरासो न वीर्या अन्नोदनः कश्चनाप उपस्य यत्प्रथमम् रत्नधेयम् बृहस्पतिम् सनितारम् धनानाम् यः संसारे सुपदे सम्भाविष्टः पुरोवसुरागमज्जोहुमानम् तपोतिभिः सजमाना अरिष्टा बृहस्पते भगवानः सुवीराः ये अस्वदा उत वासन्ति गोदा एव स्रदा सुभगास्तेषु राजाः विशर्माणम् गृणीहि वित्तमेषाम् ये भुञ्जते अवृणन्तो न भुक्तैः अपव्रतान् पृथिवेवावृधानान् ब्रह्मद्विषः सूर्याद्यावयस्व यवोहते रक्षसो देववीतामचक्रेभिस्तं मारुतो नियात यो अश्वमीं ससमानस्य निन्दात् तुच्छान् कामान् करते शिष्विधानः अमुष्टुधियस्विषुधन्वायो विश्वस्य क्षयति भेषजस्य महेशौ मनसाय रुद्रम् नमोभिर्देवमसूरम् दुवस्य नमो नसो अपसो ये सुहस्ता वृष्णः पत्नीर्नद्यो विभ्वदष्टाः सरस्वती बृहद्दिवोदरागादशस्यन्तीर्वरिवस्यन्तु शुभ्राः रसो महेशो शरणाय मेघाङ्गिरम् भरेण व्यसीं जायमानाम् जाहनादोहितुर्भक्षणासु रूपामीनानो अग्रेणोदिगन्नाः दृष्टतिस्तनयम् तम् ब्रुवन्तमिलस्पतिम् जनितर्नो नमस्याः यो अग्निवाङ्गूरनिवायत्यप्रविद्युदारोदसी उक्षमाणः एषस्तोमो श्रद्धो अच्छा रुद्रस्य सूनोऽन्योऽमृतस्याः कामो राजेह स्वस्ति वस्ति नैषस्तोमः पृथिवीमन्तरिक्षं वनस्पतीं क्रोडधीराजे अस्याः देवो देवः सुभवो भूतमह्यं मानो माता पृथिवी दुर्मरोधात् पुरो देवानि बाधे स्याम। तमस्विनो रवसा नूतनेन मयो भुवा सुप्रणीति गमेम। आनो रयं वहतमोदवीराणा विश्वान्यमृता सौभागानि। आधेनवप्रजसानूर्ण्यर्था अमर्धन्तीरुपानो यन्तु मध्वा। महोराजे बृहती सप्तविप्रो मयो भुवो जनिता जोहवीति। आविष्टुतीरमतावर्तयध्यैद्यवावाजाय पृथिवी अमृते। पिता माता मधुमजा स्वहस्ता भरे भरे नो यशसावविष्टाम्। अध्वर्यवश्च गृवां सोमधो निप्रवायवे भरतचारुशुक्राम्। भोते मनः प्रथमः पाह्यस्य देवमध्वोरनिवाते मदाय। दशक्षिपो युञ्जते बाहू अद्यं सोमस्य जातमितारा सुभस्ता। मध्वोरसं सुखवस्तिर्गिरिष्टां तनिश्चलद्दुहे शुक्रबन्धुः। असाविदेजुषाणाय सोमः रक्षाय बृहते मदाय। हरिरथे सुधरायोगे अर्वागिन्द्रप्रियाणीभूयमानः। आनो महीमरमतिं सजोषाग्नां देवीं नमसा राजहव्याम्। मधोर्मदाय बृहतीवृतज्ञामाग्ने पापशभिर्देवयानैः। अञ्जन्तियं प्रथयन्तो न विप्रावपावन्तन्नाग्निरातवन्तः। पितुर्न पुत्र उपसिप्रेषा घर्मो अग्निहृदयन्न साधि। अच्छामही बृहती सन्तमागीर्दूतो नगं त्वस्विनाहुवध्यै। अयो भुवा सरथायातमर्वागन्धं निधिं दुरमालिर्ननाभिम्। पृथव्यसो नमभुक्तिं दुरस्याहं गोष्णमुतभायोरदिक्षि। याराजोधिकारामधीनां यावाचस्य द्रविणोदाहुतत्वम्। आनामाभिर्मरुतो मक्षिविश्वानारूपेभिर्जातवेदो भुवानः। यज्ञं गिराजरितसुष्टुतिं च विश्वे गन्धमरुतो विश्वभूति। आनो दिवो बृहतः पर्वतादा सरस्वती यजतागन्तु यज्ञम्। अहं देवीयोजुषाणा घृताची शग्मान्नो वाचमुसती शृणोतु। आवेशसंनीलवृष्टं बृहन्तं बृहस्पतिं सदने सादयध्वम्। सादद्यो निन्दमादीदिवां संहिरण्यवर्णमरुषं सप्रेम। आधर्नशिर्बृहद्दिवोरराणो विश्वेभिर्गन्तोमभिर्भुवानः। नामदानपोषधीरमृद्धस्पृधातु गङ्गो वृषभो वयोधाः। मातुष्पदे परमे शुक्र आयोर्विपन्यवो రాస్పిరాసో ఆత్మన్. అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.